ध्यानश्लोकम् देवीं षोडशवर्षीयां सुस्तिः यौवनां बिम्बोष्टिं सुदतीं सुत्तां सात्पद्मनिभाननां स्वेशसम्भगवर्णां सुनीलोद्बललोचनां जगत्तात्रीं सदात्रीं सर्वेभ्यः सर्वसम्पदाम् संसारसागरे घोरे ज्योतिरूपां सदा भजे देव्यासध्यानमित्येवं स्तवनं श्रूयतां मुने। महादेव उवाच रक्ष रक्ष जगन्मातः देवि मङ्गलचण्डिके हारिगे लिबदां रासेः हर्षमङ्गलकारिके हर्षमङ्गलदक्षेश हर्षमङ्गलदायिके शुभे मङ्गले दक्षेश शुभमङ्गलचण्डिके मङ्गलमङ्गलार्हेस सर्वमङ्गलमङ्गले सदा मङ्गले देवि सर्वेषां मङ्गलालये पूज्यमङ्गलवारेस मङ्गलापुष्टदेवते पूज्यमङ्गलभूपस्य मनुवंशस्य सन्ततं मङ्गलाधिष्ठातृदेवि मङ्गलांस मङ्गले संसारमङ्गलधारे मोक्षमङ्गलदायिनि सारेस मङ्गलधारे पारेस सर्वकर्मणां प्रतिमङ्गलवारेस पूज्यमङ्गलसुखप्रदे प्लश्रुति स्तोत्रेण नेह सम्भस सदुत्वा मङ्गलाचण्डिकाम् प्रतिमङ्गलवारे राहुकालोऽसौ पूजां तत्परकदः शिवदेव्यासमङ्गलस्तोत्रं यः शृणोति समाहितः तन्मङ्गलं भवेत् तस्य तभवेत् तत् मङ्गलं वर्तते पुत्रपौत्रस्य मङ्गलं स दिने दिने।